श्री शनि अष्टोत्तरशतनाम स्तोत्रम्। ओम प्रां प्रीं प्रौं सः शनैश्चराय नमः। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः। सौम्याय सुरवन्द्याय सुरलोकविहारिणे शुकासनोपविष्टाय सुन्दराय नमो नमः। घनाय घनरूपाय घनाभरणधारिणे घनसारविलेपाय खद्धोताय नमो नमः। मंदाय मंदचेष्टाय महनीय गुणात्मने मर्त्यपावनपादाय महेशाय नमो नमः। छायापुत्राय सर्वाय शरतूणीरधारिणे चरस्थिरस्वभावाय चञ्चलाय नमो नमः। नीलवर्णाय नित्याय नीलाञ्जननिभाय च नीलाम्बरविभूषाय निश्चलाय नमो नमः। वेद्याय विधिरूपाय विरोधाधारभूमये भेदास्पदस्वभावाय वज्रदेहाय ते नमः। वैराग्याय वीराय वीतरोगभयाय च विपत्परम्परेशाय विश्ववन्द्याय ते नमः। गृध्रवाहनाय गूढाय कूर्माङ्गाय कुरूपिणे सिताय गुणाढ्याय गोचराय नमो नमः। अविद्यामूलनाशाय विद्यास्वरूपिणे आयुष्यकारणाय पदुद्धर्ते च नमो नमः। विष्णुभक्त्याय वसिने विविधागमवेदिने विधिस्तुत्याय वन्द्याय विरूपाक्षाय ते नमः। वरिष्ठाय गरिष्ठाय वज्राङ्कुशधराय च वरदाभयहस्ताय वामनाय नमो नमः। ज्येष्ठापत्नीसमेताय श्रेष्ठाय मितभाषिणे कष्टौघनाशकर्याय पुष्टिदाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। अशेषजन्मवन्द्याय विशेषफलदायिने वशीकृतजनेशाय पशूनां पतये नमः। खेचराय खगेशाय घननीलाम्बराय च काठिन्यमानसायार्य गणस्तुत्याय ते नमः। नीलछत्राय नित्याय निर्गुणाय गुणात्मने निरामयाय निद्याय वन्दनीयाय ते नमः। धीराय दिव्यदेहाय दीनार्तिहरणाय च दैन्यनाशकरायार्य जनगण्याय ते नमः। क्रूराय क्रूरचेष्टाय कामक्रोधकराय च कलत्रपुत्रशत्रुत्वा कारणाय नमो नमः। परिपोषितभक्ताय परभीतिहराय च भक्तसङ्घमनोभीष्ट फलदाय नमो नमः। इत्थं शनैश्चरायेदं
नानामष्टोत्तरं शतं प्रत्यहं प्रजपन्मर्त्यो दीर्घमायुरवाप्नुयात्। ॐ श्रीगणेशाय नमः। अथ शनैश्चरस्तोत्रप्रारम्भः। अस्य श्री शनैश्चरस्तोत्रमहामन्त्रस्य काश्यप ऋषिः अनुष्टुप् छन्दः। श्रीशनैश्चरो देवता संबीजं नं शक्तिः मम कीलकं शनैश्चर प्रसाद सिद्ध्यर्थे जपे विनियोगः करन्यासः। शनैश्चराय अंगुष्ठाभ्यां नमः। मंदगतये तर्जनीभ्यां नमः। अधोक्षजाय मध्यमाभ्यां नमः। सौराय अनामिकाभ्यां नमः। शुष्कोदराय कनिष्ठिकाभ्यां नमः। छायात्मजाय करतलकरपिष्टाभ्यां नमः। अंगन्यासः। शनैश्चराय हृदयाय नमः। मंदगतये शीर्षे स्वाहा। अथोक्षजाय शिखायै वसट। सौराय कवचाय हुं। शुष्कोदराय नेत्राय वसट। छायात्मजाय अस्त्राय फट। भूर्भुवस्वरोमिति दिग्बन्धः ध्यानम्। चापासनो गृद्धरथस्तु नीलः। प्रत्यङ्मुखकाश्यपगोत्रजातः। शशूलचापेषु गदाधरोऽभ्याम्। सौराष्ट्रदेशप्रभवश्च सौरिः। नीलाम्बरो नीलवपुः किरीटे। गृद्धासनस्थो विकृताननश्च। केयूरहारादिविभूषिताङ्गः। सदास्तु मे मन्दगते प्रसन्नः। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने नमः। सर्वात्मने तुभ्यं नमो नीलाम्बराय च। द्वादशाष्टमजन्मानि द्वितीयान्ते सुराशिषु। ये ये मे संगता दोषाः सर्वे नश्यन्तु वै प्रभो। सूत उवाच शृणुध्वं मुनयः सर्वे शनिपीडाहरं शुभं। शनिप्रीतिकरं स्तोत्रं सर्वाभीष्टफलप्रदं। पुरा कैलासशिखरे पार्वत्यै शङ्करेण च उपदिष्टं शनिस्तोत्रं प्रवक्ष्यामि तपोधना। रघुवंशेति विख्यातो राजा दशरथः प्रभु। बभूव चक्रवर्ती च सप्तद्वीपाधिपो बली। कृतिकान्ते शनौ याते दैवज्ञैर्ज्ञापितो हि सः। रोहिणी शकटं भित्त्वा शनिर्यास्यति साम्प्रतम्। इत्थं शकटभेदेन सुरासुरभयङ्करम्। द्वादशाब्दं तु दुर्भिक्षं भविष्यन्ति सुदारुणम्। देशाश्च नगरग्रामः भयभीता समन्ततः। ब्रुवन्ति सर्वलोकानां भयमेतत् समागतम्। एवमुक्तास्ततो वाक्यं मन्त्रिभिः सह पार्थिवः। व्याकुलं तु जगद्दृष्ट्वा पौरजानपदादिकं। प्रपच्छ प्रयतो राजा वसिष्ठ प्रमुखान् ऋषीन्। समाधानं किमस्यास्ति ब्रूत मे मुनिसत्तमाः। प्रजानां परिरक्षायै सर्वज्ञा सर्वदर्शिनः। तच्छ्रुत्वा मुनयः सर्वे प्रोचुरस्य बलं महत्। शनैश्चरेण शकटे तस्मिन् भिन्ने कुतः प्रजा।
अयं योगो ह्यसाध्यं तु शक्रब्रह्मादिभिस्तथा शतो सञ्चित्य मनसा सहसा पुरुरर्षभः समादाय धनुर्दिव्यं दिव्यायुधसमन्वितम् रथमारुह्य वेगेन गतो नक्षत्रमण्डलम् शपादयोजनं लक्ष्यं सूर्यस्योपरि संस्थितम् रोहिणी पृष्ठतः स्थाप्य राजा दशरथस्तदा रथे तु काञ्चने दिव्ये सर्वरत्नविभूषिते हंसवर्णहयैर्युक्ते महाकेतु समुच्छिते दीप्यमानो महारक्ता किरीटकटकादिभिः दीप्यमानो महारक्ता किरीटकटकादिभिः बभ्रानसा तदाकाशे द्वितीय इव भास्कर अकारणचूर्णचापेन संहारस्त्रं न्ययोजयत् संहारस्त्रं स निर्दृष्ट्वा सुरासुरभयङ्करम् कृतिकान्ते तदा स्थित्वा प्रविशन् किल रोहिणीम् दृष्ट्वा दशरथं चाग्रे ततस्तौ स भ्रुकुटी मुखः हसित्वा तभ्ययात् स्वरे हृदं वचनमब्रवीत् पौरुषं तव राजेन्द्र सुरासुरभयङ्करम् देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः मयावलोकिताः सर्वे दैन्यमासो व्रजन्ति ते तुष्टोऽहं तव राजेन्द्र तपसा पौरुषेण च वरं ब्रूहि प्रदास्यामि मनसा यदभीप्सितम् दशरथ उवाच प्रसादं कुरु मे सौरे वरदो यदि मे स्थितः अद्य प्रभृति मे राष्ट्रे प्रीडा कार्या न कस्यचित् रोहिणी भेदयित्वा तो न गतव्यं त्वया सने सरितः सागरा सर्वे यावच्चन्द्रार्कमेदिनी द्वादशाब्दं तु दुर्भिक्षं न कदाचित् भविष्यति याचित्तं तु मया सौरे नान्यमिच्छाम्यहं वरम् एवमस्त्विति सुप्रीतो वरं प्रादातु शाश्वतम् कीर्तिरेषा त्वदीया च त्रैलोक्ये सम्भविष्यते प्राप्य चैनं वरं राजा कृतकृतो भवत्तदा एवं वरं तु सम्प्राप्य दृष्टरोमा स पार्थिवः रथोपस्थे धनुस्थाप्य भूत्वा चैव कृताञ्जलिः ध्यात्वा सरस्वते देवे गणनाथं विनायकम् राजा दशरथस्तोत्रं सौरेरिमदथाकरोत् अथ स्तोत्रं दशरथ उवाच नमः कृष्णाय नीलाय शिखिकण्ठनिभाय च नमो नीलमुखाब्जाय नीलोत्पतनिभाय च नमो निर्मांसदेहाय दीर्घसमश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयानक नमः पुरुषनेत्राय स्थूलरोडे नमो नमः नमो नित्यं क्षुधार्थाय अतृप्ताय नमो नमः नमो दीर्घाय शुष्काय कालदृष्टाय ते नमः नमस्ते घोररूपाय दुर्निरीक्षाय ते नमः नमो घोराय रौद्राय भीषणाय करालिने नमस्ते सर्वभक्षाय वले मुख नमोऽस्तु ते सूर्यपुत्र नमस्तेस्तु भास्करो भयदायिने अधोष्ठे नमस्तेस्तु संवर्तक नमो नमः नमो मन्दगते तुभ्यं निस्त्रिसाय नमो नमः नमो दुस्सहदेहाय
नित्ययोगरताय च ज्ञानदृष्टे नमस्तेस्तु कश्यपात्मजसूनवे तुष्टो ददासि त्वं राज्यं क्रुद्धो हरसि तत्क्षणात् देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः त्वयावलोकिताः सर्वे दैन्यमासो व्रजन्ति ते ब्रह्मा शक्रोयमश्चैव ऋषयः सप्तसागराः राज्यभ्रष्टा भवन्तेह तव दृष्ट्यावलोकिता देशाश्च नगरग्रामः दीपाश्च गिरयस्तथा सरितः सागराः सर्वे नाशं नश्यन्ति समूलतः प्रसादं कुरु मे सौरे वरदोषे महाबल इति स्तोत्रम् एवमुक्तास्तदा सौरिः ग्रहराजो महाबलः अब्रवीच्च स निर्वाक्यं दृष्टरोमा सभास्करिः स निर्वाच तुष्टोऽहं तव राजेन्द्र स्तोत्रेणानेन सुब्रत वरं ब्रूहि प्रदास्यामि मनसा यदि भीप्सितं दशरथ उवाच प्रसन्नो यदि मे सौरे पीडा कुरु न कस्यचिद् देवासुरमनुष्याणां पशुपन्नगपक्षिणां स निर्वाच ग्रहणाश्च ग्रहाज्ञेया ग्रहापीडाकरा स्मृताः अदेयोऽपि वरोऽस्माभिः तुष्टोऽहं तु ददामि ते देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः पशुपक्षी मृगाः वृक्षा पीडा मुञ्चन्तु सर्वदा त्वया प्रोक्तमिदं स्तोत्रं या पठेद्दिह मानवः एककालं क्वचित् कालं पीडा मुञ्चापि तस्य वै मृत्युस्थाने गतो वापि जन्मव्ययगतोऽपि वा पठन्ते श्रद्धया युक्तः शुचिः स्नात्वा समाहितः समिपत्रे सभर्यश्च प्रतिमां लोहजा मम माशौदानं तिलैर्मिश्रं दद्याल्लोहं तु दक्षिणां कृष्णाङ्गं महिषं वस्त्रं मानुदिश्य द्विजातये मदिने तु विशेषेण स्तोत्रेणानेन पूजयेत् पूजयित्वा जपेत् स्तोत्रं भुक्त्वा चैव कृताञ्जलिः तस्य पीडां न चैवाहं करिष्यामि कदाचन गोचरे जन्मलग्ने वा दशास्वन्तर्दशासु च रक्षामि सततं तस्य पीडास्वनग्रहस्य च अनेनैव प्रकारेण पीडामुक्तं जगद्भवेत् सूत उवाच वरद्वयं तु सम्प्राप्य राजा दशरथस्तदा मेने कृतास्थमात्मानं नमस्कृत्य शनैश्चरं शनिना चाभ्ययुज्ञातः स्वस्थानं गमत् नृपः स्वस्थानं च ततो गत्वा प्राप्तकामो भवत्तदा कोणः शनैश्चरो मन्दः छाया हृदयनन्दनः मार्तण्डजस्तथा सौरिः पाताङ्गिर्ग्रहनायकः ब्रह्मण्यः क्रूरकर्मा च नीलवस्त्रोञ्जनद्धुतिः द्वादशैतानि नामानि यः पठेच्च दिने दिने विषमस्तोऽपि भगवान् सुप्रीतस्य तस्य जायते मन्दवारे शुचि स्नात्वा मिताहारो जितेन्द्रियः तद्वर्णकुसुमैर्युक्तं सर्वाङ्गं द्विजसत्तमाः पूरयित्वान्नपान्नादये स्तोत्रं यः प्रयतः पठेत् पुत्रकामो लभेत् पुत्रं धनकामो लभेत् धनं राज्यकामो लभेत् राज्यं जयार्थे विजयी भवेत् आयुष्कामो लभेदायुः श्रीकामः श्रियमाप्नुयात् यद्यदिच्छति तत्सर्वं भगवान् भक्तवत्सलः चिन्तितानि च सर्वाणि
ददाति न च संशयः। श्री शनि अष्टोत्तरशतनाम स्तोत्रम्। ॐ प्रां प्रीं प्रौं सः शनैश्चराय नमः। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः। सौम्याय सुरवन्द्याय सुरलोकविहारिणे शुकासनोपविष्टाय सुन्दराय नमो नमः। घनाय घनरूपाय घनाभरणधारिणे घनसारविलेपाय खद्धोताय नमो नमः। मन्दाय मन्दचेष्टाय महनीयगुणात्मने मर्त्यपावनपादाय महेशाय नमो नमः। छायापुत्राय सर्वाय शरतूणीरधारिणे चरस्थिरस्वभावाय चञ्चलाय नमो नमः। नीलवर्णाय नित्याय नीलाञ्जननिभाय च नीलाम्बरविभूषाय निश्चलाय नमो नमः। वेद्याय विधिरूपाय विरोधाधारभूमये भेदास्पदस्वभावाय वज्रदेहाय ते नमः। वैराग्याय वीराय वीतरोगभयाय च विपत्परम्परेशाय विश्ववन्द्याय ते नमः। गृध्रवाहनाय गूढाय कुर्माङ्गाय कुरूपिणे स्थिताय गुणाढ्याय गोचराय नमो नमः। अविद्यामूलनाशाय विद्यास्वरूपिणे आयुष्यकारणाय पदुद्धर्ते च नमो नमः। विष्णुभक्त्याय वसिने विविधागमवेदिने विधिस्तुत्याय वन्द्याय विरूपाक्षाय ते नमः। वरिष्ठाय गरिष्ठाय वज्राङ्कुशधराय च वरदाभयहस्ताय वामनाय नमो नमः। ज्येष्ठापत्नीसमेताय श्रेष्ठाय मितभाषिणे कष्टौघनाशकर्याय पुष्टिदाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। अशेषजन्मवन्द्याय विशेषफलदायिने वशीकृतजनेशाय पशूनां पतये नमः। खेचराय खगेशाय घननीलाम्बराय च काठिन्यमानसायार्य गणस्तुत्याय ते नमः। नीलछत्राय नित्याय निर्गुणाय गुणात्मने निरामयाय निद्याय वन्दनीयाय ते नमः। धीराय दिव्यदेहाय दीनार्तिहरणाय च दैन्यनाशकरायार्य जनगण्याय ते नमः। क्रूराय क्रूरचेष्टाय कामक्रोधकराय च कलत्रपुत्रशत्रुत्वा कारणाय नमो नमः। परिपोषितभक्ताय परभीतिहराय च भक्तसङ्घमनोभीष्ट
फलदाय नमो नमः। इत्थं शनैश्चरायेदं नानामष्टोत्तरं शतं प्रत्यहं प्रजपन्मर्त्यो दीर्घमायुरवाप्नुयात्। ॐ श्रीगणेशाय नमः। अथ शनैश्चरस्तोत्रप्रारम्भः। अस्य श्री शनैश्चरस्तोत्रमहामन्त्रस्य काश्यप ऋषिः अनुष्टुप् छन्दः। श्रीशनैश्चरो देवता संबीजं नं शक्तिः मम कीलकं शनैश्चर प्रसाद सिद्ध्यर्थे जपे विनियोगः करन्यासः। शनैश्चराय अंगुष्ठाभ्यां नमः। मंदगतये तर्जनीभ्यां नमः। अधोक्षजाय मध्यमाभ्यां नमः। सौराय अनामिकाभ्यां नमः। शुष्कोदराय कनिष्ठिकाभ्यां नमः। छायात्मजाय करतलकरपिष्टाभ्यां नमः। अंगन्यासः। शनैश्चराय हृदयाय नमः। मंदगतये शीर्षे स्वाहा। अथोक्षजाय शिखायै वसट। सौराय कवचाय हुं। शुष्कोदराय नेत्राय वसट। छायात्मजाय अस्त्राय फट। भूर्भुवस्वरोमिति दिग्बन्धः ध्यानम्। चापासनो गृद्धरथस्तु नीलः। प्रत्यङ्मुखकाश्यपगोत्रजातः। शशूलचापेषु गदाधरोऽभ्याम्। सौराष्ट्रदेशप्रभवश्च सौरिः। नीलाम्बरो नीलवपुः किरीटे। गृद्धासनस्थो विकृताननश्च। केयूरहारादिविभूषिताङ्गः। सदास्तु मे मन्दगते प्रसन्नः। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने नमः। सर्वात्मने तुभ्यं नमो नीलाम्बराय च। द्वादशाष्टमजन्मानि द्वितीयान्ते सुराशिषु। ये ये मे संगता दोषाः सर्वे नश्यन्तु वै प्रभो। सूत उवाच शृणुध्वं मुनयः सर्वे शनिपीडाहरं शुभं। शनिप्रीतिकरं स्तोत्रं सर्वाभीष्टफलप्रदं। पुरा कैलासशिखरे पार्वत्यै शङ्करेण च उपदिष्टं शनिस्तोत्रं प्रवक्ष्यामि तपोधना। रघुवंशेति विख्यातो राजा दशरथः प्रभु। बभूव चक्रवर्ती च सप्तद्वीपाधिपो बली। कृतिकान्ते शनौ याते दैवज्ञैर्ज्ञापितो हि सः। रोहिणी शकटं भित्त्वा शनिर्यास्यति साम्प्रतम्। इत्थं शकटभेदेन सुरासुरभयङ्करम्। द्वादशाब्दं तु दुर्भिक्षं भविष्यन्ति सुदारुणम्। देशाश्च नगरग्रामः भयभीता समन्ततः। ब्रुवन्ति सर्वलोकानां भयमेतत् समागतम्। एवमुक्तास्ततो वाक्यं मन्त्रिभिः सह पार्थिवः। व्याकुलं तु जगद्दृष्ट्वा पौरजानपदादिकम्। प्रपच्छ प्रयतो राजा वसिष्ठ प्रमुखान् ऋषीन्। समाधानं किमस्यास्ति
ब्रूत मे मुनिसत्तमाः प्रजानां परिरक्षायै सर्वज्ञा सर्वदर्शिनः तच्छ्रुत्वा मुनयः सर्वे प्रोचुरस्य बलं महत् शनैश्चरेण सकटे तस्मिन् भिन्ने कुतः प्रजा अयं योगो ह्यसाध्यं तु शक्रब्रह्मादिभिस्तथा शतो सञ्चित्य मनसा सहसा पुरुरर्षभः समादाय धनुर्दिव्यं दिव्यायुधसमन्वितम् रथमारुह्य वेगेन गतो नक्षत्रमण्डलम् शपादयोजनं लक्ष्यं सूर्यस्योपरि संस्थितम् रोहिणी पृष्ठतः स्थाप्य राजा दशरथस्तदा रथे तु काञ्चने दिव्ये सर्वरत्नविभूषिते हंसवर्णहयैर्युक्ते महाकेतु समुच्छिते दीप्यमानो महारक्ता किरीटकटकादिभिः दीप्यमानो महारक्ता किरीटकटकादिभिः बभ्रानसा तदाकाशे द्वितीय इव भास्कर अकारणचूर्णचापेन संहारस्त्रं न्ययोजयत् संहारस्त्रं स निर्दृष्ट्वा सुरासुरभयङ्करम् कृतिकान्ते तदा स्थित्वा प्रविशन् किल रोहिणीम् दृष्ट्वा दशरथं चाग्रे ततस्तौ स भ्रुकुटी मुखः हसित्वा तभ्ययात् स्वरे हृदं वचनमब्रवीत् पौरुषं तव राजेन्द्र सुरासुरभयङ्करम् देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः मयावलोकिताः सर्वे दैन्यमासो व्रजन्ति ते तुष्टोऽहं तव राजेन्द्र तपसा पौरुषेण च वरं ब्रूहि प्रदास्यामि मनसा यदभीप्सितं दशरथ उवाच प्रसादं कुरु मे सौरे वरदो यदि मे स्थितः अद्य प्रभृति मे राष्ट्रे प्रीडा कार्या न कस्यचित् रोहिणी भेदयित्वा तो न गतव्यं त्वया सने सरितः सागरा सर्वे यावच्चन्द्रार्कमेदिनी द्वादशाब्दं तु दुर्भिक्षं न कदाचित् भविष्यति याचित्तं तु मया सौरे नान्यमिच्छाम्यहं वरम् एवमस्त्विति सुप्रीतो वरं प्रादातु शाश्वतम् कीर्तिरेषा त्वदीया च त्रैलोक्ये सम्भविष्यते प्राप्य चैनं वरं राजा कृतकृतो भवत्तदा एवं वरं तु सम्प्राप्य दृष्टरोमा स पार्थिवः रथोपस्थे धनुस्थाप्य भूत्वा चैव कृताञ्जलिः ध्यात्वा सरस्वती देवी गणनाथं विनायकम् राजा दशरथः स्तोत्रं सौरेरिमदथाकरोत् अथ स्तोत्रं दशरथ उवाच नमः कृष्णाय नीलाय शिखिकण्ठनिभाय च नमो नीलमुखाब्जाय नीलोत्पतनिभाय च नमो निर्मांसदेहाय दीर्घसमश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयानक नमः पुरुषनेत्राय स्थूलरोणे नमो नमः नमो नित्यं क्षुधार्थाय अतृप्ताय नमो नमः नमो दीर्घाय शुष्काय कालदृष्टाय ते नमः नमस्ते घोररूपाय दुर्निरीक्षाय ते नमः नमो घोराय रौद्राय
भीषणाय करालिने नमस्ते सर्वभक्षाय वलिमुख नमोऽस्तु ते सूर्यपुत्र नमस्तेस्तु भास्करो भयदायिने अधोष्ठे नमस्तेस्तु संवर्तक नमो नमः नमो मन्दगते तुभ्यं निस्त्रिसाय नमो नमः नमो दुस्सहदेहाय नित्ययोगरताय च ज्ञानदृष्टे नमस्तेस्तु कश्यपात्मजसूनवे तुष्टो ददासि त्वं राज्यं क्रुद्धो हरसि तत्क्षणात् देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः त्वयावलोकिताः सर्वे दैन्यमासो व्रजन्ति ते ब्रह्मा शक्रो यमश्चैव ऋषयः सप्तसागराः राज्यभ्रष्टा भवन्तेह तव दृष्ट्यावलोकिता देशाश्च नगरग्रामः दीपाश्च गिरयस्तथा सरितः सागराः सर्वे नाशं नश्यन्ति समूलतः प्रसादं कुरु मे सौरे वरदोषे महाबल इति स्तोत्रम् एवमुक्तास्तदा सौरिः ग्रहराजो महाबलः अब्रवीच्च स निर्वाक्यं दृष्टरोमा सभास्करिः स निर्वाच तुष्टोऽहं तव राजेन्द्र स्तोत्रेणानेन सुब्रत वरं ब्रूहि प्रदास्यामि मनसा यदि भीप्सितं दशरथ उवाच प्रसन्नो यदि मे सौरे पीडा कुरु न कस्यचिद् देवासुरमनुष्याणां पशुपन्नगपक्षिणां स निर्वाच ग्रहणाश्च ग्रहाज्ञेया ग्रहापीडाकरा स्मृताः अदेयोऽपि वरोऽस्माभिः तुष्टोऽहं तु ददामि ते देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः पशुपक्षी मृगाः वृक्षा पीडा मुञ्चन्तु सर्वदा त्वया प्रोक्तमिदं स्तोत्रं या पठेद्दिह मानवः एककालं क्वचित्कालं पीडा मुञ्चापि तस्य वै मृत्युस्थाने गतो वापि जन्मव्ययगतोऽपि वा पठन्ते श्रद्धया युक्तः शुचिः स्नात्वा समाहितः समिपत्रे सभर्यश्च प्रतिमां लोहजा मम माशौ दानं तिलैर्मिश्रं दद्याल्लोहं तु दक्षिणां कृष्णाङ्गं महिषं वस्त्रं मानुदिश्य द्विजातये मदिने तु विशेषेण स्तोत्रेणानेन पूजयेत् पूजयित्वा जपेत् स्तोत्रं भुक्त्वा चैव कृताञ्जलिः तस्य पीडां न चैवाहं करिष्यामि कदाचन गोचरे जन्मलग्ने वा दशास्वन्तर्दशासु च रक्षामि सततं तस्य पीडास्वनग्रहस्य च अनेनैव प्रकारेण पीडामुक्तं जगद्भवेत् सूत उवाच वरद्वयं तु सम्प्राप्य राजा दशरथस्तदा मेने कृतास्थमात्मानं नमस्कृत्य शनैश्चरं शनिना चाभ्ययुज्ञातः स्वस्थानं गमत् नृपः स्वस्थानं च ततो गत्वा प्राप्तकामो भवत्तदा कोणः शनैश्चरो मन्दः छाया हृदयनन्दनः मार्तण्डजस्तथा सौरिः पाताङ्गिर्ग्रहनायकः ब्रह्मण्यः क्रूरकर्मा च नीलवस्त्रोञ्जनद्धुतिः
द्वादशैतानि नामानि यः पठेच्च दिने दिने विषमस्तोऽपि भगवान् सुप्रीतस्य तस्य जायते। मन्दवारे शुचि स्नात्वा मिताहारो जितेन्द्रियः तद्वर्णकुसुमैर्युक्तं सर्वाङ्गं द्विजसत्तमाः पूरयित्वान्नपान्नादये स्तोत्रं यः प्रयतः पठेत् पुत्रकामो लभेत् पुत्रं धनकामो लभेत् धनं राज्यकामो लभेत् राज्यं जयार्थी विजयी भवेत् आयुष्कामो लभेदायुः श्रीकामः श्रियमाप्नुयात् यद्यदिच्छति तत्सर्वं भगवान् भक्तवत्सलः चिन्तितानि च सर्वाणि ददाति न च संशयः। श्री शनि अष्टोत्तरशतनाम स्तोत्रम्। ॐ प्रां प्रीं प्रौं सः शनैश्चराय नमः। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः। सौम्याय सुरवन्द्याय सुरलोकविहारिणे शुकासनोपविष्टाय सुन्दराय नमो नमः। घनाय घनरूपाय घनाभरणधारिणे घनसारविलेपाय खद्धोताय नमो नमः। मन्दाय मन्दचेष्टाय महनीयगुणात्मने मर्त्यपावनपादाय महेशाय नमो नमः। छायापुत्राय सर्वाय शरतूणीरधारिणे चरस्थिरस्वभावाय चञ्चलाय नमो नमः। नीलवर्णाय नित्याय नीलाञ्जननिभाय च नीलाम्बरविभूषाय निश्चलाय नमो नमः। वेद्याय विधिरूपाय विरोधाधारभूमये भेदास्पदस्वभावाय वज्रदेहाय ते नमः। वैराग्याय वीराय वीतरोगभयाय च विपत्परम्परेशाय विश्ववन्द्याय ते नमः। गृध्रवाहनाय गूढाय कुर्माङ्गाय कुरूपिणे स्थिताय गुणाढ्याय गोचराय नमो नमः। अविद्यामूलनाशाय विद्यास्वरूपिणे आयुष्यकारणाय पदुद्धर्ते च नमो नमः। विष्णुभक्त्याय वसिने विविधागमवेदिने विधिस्तुत्याय वन्द्याय विरूपाक्षाय ते नमः। वरिष्ठाय गरिष्ठाय वज्राङ्कुशधराय च वरदाभयहस्ताय वामनाय नमो नमः। ज्येष्ठापत्नीसमेताय श्रेष्ठाय मितभाषिणे कष्टोघनाशकर्याय पुष्टिदाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। अशेषजन्मबन्द्याय विशेषफलदायिने वशीकृतजनेशाय पशूनां पतये नमः। खेचराय खगेशाय घननीलाम्बराय च काठिन्यमानसायार्य
गणस्तुत्याय ते नमः नीलछत्राय नित्याय निर्गुणाय गुणात्मने निरामयाय नित्याय वन्दनीयाय ते नमः धीराय दिव्यदेहाय दीनार्त्रिहरणाय च दैन्यनाशकरायार्य जनगण्याय ते नमः क्रूराय क्रूरचेष्टाय कामक्रोधकराय च कलत्रपुत्रशत्रुत्वा कारणाय नमो नमः परिपोषितभक्ताय परभीतिहराय च भक्तसङ्घमनोभीष्ट फलदाय नमो नमः इत्थं शनैश्चरायेदं नानामष्टोत्तरं शतं प्रत्यहं प्रजपन्मर्त्यो दीर्घमायुरवाप्नुयात्।